अथ 94तमः सर्गः। दीर्घकालोषितस्तस्मिन् गिरौ गिरिवरप्रियः वैदेह्याः प्रियमाकाङ्क्षन् स्वम् च चित्तम् विलोभयन्। अथ दाशरथिश्चित्रम् चित्रकूटमदर्शयत्। भार्याममरसङ्काशः शचीमिव पुरन्दरः। न राज्यभ्रंशनम् भद्रेण सुहृद्भिर्विलाभवः। मनो मे बाधते दृष्ट्वा रमणीयमिमम् गिरिम्। पश्ये ममचलम् भद्रे नानाद्विजगणायुतम्। शिखरैः खमिवोद्विद्धैर्धातुमद्भिर्विभूषितम्। केचिद्रजतसङ्काशाः केचित्क्षतजसन्निभाः। पीतमाञ्जिष्ठवर्णाश्च केचिन्मणिवरप्रभाः। पुष्पार्ककेतकाभाश्च केचिज्योतिरसप्रभाः। विराजन्ते चलेन्द्रस्य देशाधातुविभूषिताः। नानामृगगणैर्द्वीपितरक्ष्वृक्षगणैर्वृतः। अदुष्टैर्भात्ययम् शैलो बहुपक्षिसमाकुलः। आम्रजम् वसनैर्लोध्रैः प्रियालैः पनसैर्धवैः। अङ्कोलैर्भव्यति निशैर्बिल्वतिन्दुकवेणुभिः। काश्मर्यारिष्टवर्णैर्मधुकैस्तिलकैरपि। बदर्यामलकैर्नीपैर्वेत्रधन्वनबीजकैः। पुष्पवद्भिः फलोपेतैश्छायावद्भिर्मनोरमैः। एवमादिभिराकीर्णः श्रियम् पुष्यत्ययम् गिरिः। शैलप्रस्थेषु रम्येषु पश्येमान् कामहर्षणान्। किन्नरान् द्वन्द्वशो भद्रे रममाणान् मनस्विनः। शाखावसक्तान् खड्गांश्च प्रवराण्यम्बराणि च। पश्य विद्याधरस्त्रीणाम् क्रीडोद्देशान् मनोरमान्। जलप्रपातैरुद्भेदैर्निष्पन्दैश्च क्वचित् क्वचित्। स्रवद्भिर्भात्ययम् शैलस्रवन्मद इव द्विपः। गुहासमीरणो गन्धान् नानापुष्पभवान् बहून्। घ्राणतर्पणमभ्येत्य कन्नरम् न प्रहर्षयेत्। यदीह शरदोऽनेकास्त्वया सार्धमनिन्दिते। लक्ष्मणेन च वत्स्यामि न माम् शोकः प्रदर्शति। बहुपुष्पफले रम्ये नानाद्विजगणायुते। विचित्रशिखरे ह्यस्मिन् रतवानस्मि भामिनी। अनेन वनवासेन मम प्राप्तम् फलद्वयम्। पितुश्चानृण्यता धर्मे भरतस्य प्रियम् तथा। वैदेहिरमसे कच्चिच्चित्रकूटे मया सह। पश्यन्ति विविधान् भावान् मनोवाक्कायसम्मतान्। इदमेवामृतम् प्राहुराज्ञिराजर्षयः परे। वनवासम् भवार्थाय प्रेत्य मे प्रपितामहाः। शिलाः शैलस्य शोभन्ते विशालाः शतशोभितः। बहुला बहुलैर्वर्णैर्नीलपीतसितारुणैः। निशिभान्त्यचलेन्द्रस्य हुताशनशिखा इव। ओषध्यः स्वप्रभालक्ष्म्या भ्राजमानाः सहस्रशः। केचित्क्षयनिभादेशाः केचिदुद्यानसन्निभाः। केचिदेकशिलाभान्ति पर्वतस्यास्य भामिनी। भित्त्वेव वसुधा भाति चित्रकूटः समुत्थितः। चित्रकूटस्य कूटोऽयम् दृश्यते सर्वतः शुभः। कुष्ठस्थगरपुन्नागभूर्जपत्रोत्तरच्छदान्। कामिनाम् स्वास्तरान् पश्य कुशेशयदलायुतान्। वृजिताश्चापविद्धाश्च दृश्यन्ते कमलस्रजः। कामिभिर्वनिते पश्य फलानि विविधानि च। वस्वौकसाराम् नलिनीमतीत्यैवोत्तरान् कुरून्। पर्वतश्चित्रकूटोऽसौ बहुमूलफलोदकः। इमम् तु कालम् वनिते विजह्रिवांस्त्वया च सीते सह लक्ष्मणेन। रतिम् प्रपत्स्ये कुलधर्मवर्धिनीम् सताम् पथि स्वैर्नियमैः परैः स्थितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 94तमः सर्गः।